अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याम् वैराग्य साम्राज्यद पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्व वारासिनी शाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्याम् दूरीकृतानम्र विपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नालीकनिकासपादाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टाततिप्रदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नृपालिमौली व्रजरत्नकान्ति सरिद्विराजत्जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कते नमो नमः श्री गुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाढ्यादिसंशोणवाडवाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् समाधिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्याम् रामाधवान्द्री स्थिरभक्तिदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् स्वारार्चपाराणा अखिलेष्टदाभ्यां स्वाहा साहा यक्षधुरन्धराभ्यां स्वाताश्च भावप्रदपूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याम् वैराग्य साम्राज्यद पूजनाभ्यां नमो नमः श्री गुरुपादुकाभ्याम् कवित्व वारासिनी शाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्याम् दूरीकृतानम्र विपत्तिताभ्यां नमो नमः श्री गुरुपादुकाभ्याम् नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो
नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टाततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नृपालिमौली व्रजरत्नकान्ति सरिद्विराजत्जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कतेः नमो नमः श्रीगुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाढ्यादिसंशोणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्याम् रामाधवान्द्री स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वारार्चपाराणा अखिलेष्टदाभ्यां स्वाहा साहा यक्षधुरन्धराभ्यां स्वाताश्च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याम् वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववारासिनीशाकराभ्यां दौर्भाग्यदावाबुधमालिकाभ्यां दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नालीकनिकासपादाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टाततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नृपालिमौली व्रजरत्नकान्ति सरिद्विराजत्जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कतेः नमो नमः श्रीगुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाढ्यादिसंशोणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां
प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्याम् रामाधवान्द्री स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वारार्चपारायणा अखिलेष्टदाभ्याम् स्वाहा साहा यक्षधुरन्धराभ्याम् स्वाताश्च भाव प्रदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्याम् विवेकवैराग्यनिधिप्रदाभ्याम् बोधप्रदाभ्याम् द्रुतमोक्षदाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याम् वैराग्य साम्राज्यद पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववारासिनी शाकराभ्यां दौर्भाग्यदावाम्बुदमालिकाभ्याम् दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नालीकनिकासपादाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टाततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नृपालिमौलिव्रजरत्नकान्ति सरिद्विराजत्जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कतेः नमो नमः श्रीगुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाढ्यादिसंशोणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्क प्रदवैभवाभ्यां समाधिदान व्रतदीक्षिताभ्याम् रामाधवान्द्री स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वारार्चपारायणा अखिलेष्टदाभ्याम् स्वाहा साहा यक्षधुरन्धराभ्याम् स्वाताश्च भाव प्रदपूजनाभ्याम् नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्याम्
बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याम्। वैराग्य साम्राज्यद पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। कवित्ववारासिनी शाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्याम्। दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। नालीकनिकासपादाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टाततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। नृपालिमौली व्रजरत्नकान्ति सरिद्विराजत् जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कते नमो नमः श्रीगुरुपादुकाभ्याम्। पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाड्यादिसंशोणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्याम्। रामाधवान्द्री स्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। स्वारार्चपाराणा अखिलेष्टदाभ्यां स्वाहा साहा यक्षधुरन्धराभ्यां स्वाताश्च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। कामादिसर्प व्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। अनंत संसार समुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याम्। वैराग्य साम्राज्यद पूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम्। कवित्ववारासिनी शाकराभ्यां दौर्भाग्यदावां बुधमालिकाभ्याम्। दूरीकृतानम्रविपत्तिताभ्यां नमो नमः
नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नालीकनिकासपादाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टाततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नृपालिमौलिव्रजरत्नकान्ति सरिद्विराजत्जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कतेः नमो नमः श्रीगुरुपादुकाभ्याम् पापान्धकारार्कपरम्पराभ्यां तापत्रयागीन्द्रखगेश्वराभ्यां जाढ्यादिसंशोणवाडवाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् समाधिषट्कप्रदवैभवाभ्यां समाधिदानव्रतदीक्षिताभ्याम् रामाधवान्द्रिस्थिरभक्तिदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् स्वारार्चपाराणा अखिलेष्टदाभ्यां स्वाहा साहा यक्षधुरन्धराभ्यां स्वाताश्च भावप्रदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कामादिसर्पव्रजगारुडाभ्यां विवेकवैराग्यनिधिप्रदाभ्यां बोधप्रदाभ्यां द्रुतमोक्षदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् अनन्तसंसारसमुद्रतारा नौकायिताभ्यां गुरुभक्तिदाभ्याम् वैराग्यसाम्राज्यदपूजनाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् कवित्ववारासिनीशाकराभ्यां दौर्भाग्यदावाम्बुधमालिकाभ्याम् दूरीकृतानम्रविपत्तिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नताययोः श्रीपतितां समीयुः कदाचिदप्यासु दरिद्रवर्या मूकाश्च वाचस्पतितां हिताभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नालीकनिकासपादाहृताभ्यां नानाविमोहादिनिवारिकाभ्यां नमज्जनाभीष्टाततिप्रदाभ्यां नमो नमः श्रीगुरुपादुकाभ्याम् नृपालिमौलिव्रजरत्नकान्ति सरिद्विराजत्जुषकन्यकाभ्यां नृपत्वदाभ्यां नतलोकपङ्कतेः नमो नमः श्रीगुरुपादुकाभ्याम्
पापान्धकारार्कपरम्पराभ्यां तापत्रयाहीन्द्रखगेश्वराभ्यां जाढ्यादिसंशोणवाडवाभ्याम्